सुप्रभात फ्रेंड्स। आजना संस्कृत लेक्चर में आप सौનું स्वागत है। આપણે જોઈ રહ્યા હતા ગદ્યના સંસ્કૃત સવાલ જવાબ, ક્વેશ્ચન આન્સર ગદ્યના। આપણે 1 થી 11 પાઠ, એમાં જે પાઠ જે છે ચેપ્ટર ગદ્યખંડ કે ગદ્ય પાઠ, એમના સંસ્કૃત ક્વેશ્ચન આન્સર જોયા હતા। આગળના જે ગદ્ય પાઠો છે તેમના ક્વેશ્ચન આન્સર છે એ આપણે આજના લેક્ચરમાં જોઈશું। તો શરૂ કરીએ આપણે ચેપ્ટર 12 કલિકાલ સર્વજ્ઞ હેમચંદ્રાચાર્યથી। બરાબર। માલવ વિજયેન કહ ધનસ્ય स्वामित्वं प्राप्तवान्। मालव विजय सिद्धराज जयसिंह धनस्य स्वामित्वं प्राप्तवान्। હવે અહીંયા તમને એવું થશે કે ભાઈ ક્વેશ્ચનમાં માલવ વિજયેન અને આન્સરમાં માલવ વિજય, હકીકતમાં આન્સરમાં થોડીક પ્રિન્ટ મિસ્ટેક છે। એમાં પણ ક્વેશ્ચનની જેમ જ માલવ વિજયેન સિદ્ધરાજ જયસિંહ ધનસ્ય સ્વામિત્વં પ્રાપ્તવાન, એ રીતે આન્સર આવશે। માલવ વિજયેન જયસિંહસ્ય હસ્તે કિમ આગતઃ। માલવ વિજયેન जयसिंहस्य हस्ते नृपतेः यशोवर्मणः ग्रन्थागारः अपि आगतः। मालव विजयं कृत्वा सिद्धराजः कस्य सर्वं धनं गृहीत्वा अणहिलपुरं प्रत्यागतवान्। અહીંયા ગૃહિત્વામાં પ્રિન્ટ મિસ્ટેક તો આ રહી ગયો છે, તો શબ્દ રહી ગયો છે અક્ષર। માલવ વિજયમ કૃત્વા સિદ્ધરાજः નૃપतेः यशोवर्मण सर्वं धनं गृहीत्वा अणहिलपुरं प्रत्यागतवान्। यशोवर्मणः धनेन सह अन्यत् किम् आसीत्। यशोवर्मणः धनेन सह अन्यत् भोजेन विरचितं सरस्वती कण्ठाभरणम् आसीत्। सिद्धराजः आचार्य हेमचंद्रम किं निवेदितवान्। सिद्धराजः आचार्य हेमचंद्रम निवेदितवान्। भवान् भोजव्याकरण सदृशं व्याकरणं विरचयन्तु। हेमचंद्राचार्यः कं व्याकरणग्रन्थं रचितवान्। हेमचंद्राचार्यः सिद्धहेम व्याकरणं नाम व्याकरणग्रन्थं रचितवान्। हेमचंद्राचार्यः कुत्र लब्धजनिः। हेमचंद्राचार्यः गुर्जरप्रदेशे लब्धजनिः। हेमचंद्राचार्यः केन ग्रन्थेन प्रसिद्धः अस्ति। हेमचंद्राचार्यः
सिद्धहेम व्याकरण नामना व्याकरणेन ग्रंथेन प्रसिद्धः अस्ति। हेमचंद्राचार्येण विरचितस्य महाकाव्यस्य नाम किम् अस्ति? हेमचंद्राचार्येण विरचितस्य महाकाव्यस्य नाम चालुक्यवंशकीर्तनं द्वयाश्रयं वा अस्ति। कस्य निवेदनेन प्रेरिताः हेमचंद्राचार्याः व्याकरणग्रन्थं रचितवन्तः? सिद्धराजस्य जयसिंहस्य निवेदनेन प्रेरिताः हेमचंद्राचार्य एकम् अपूर्वं व्याकरणग्रन्थं रचितवन्तः। जयसिंहः कं नृपतिं पराजितवान्? सिद्धराज जयसिंह यशोवर्मन् नृपतिं पराजितवान्। सिद्धहेम व्याकरणस्य षट्सु अध्यायेषु कस्य व्याकरणं वर्तते? सिद्धहेम व्याकरणस्य षट्सु अध्यायेषु संस्कृतस्य व्याकरणं वर्तते। चैप्टर 13 ગીતામૃતમ પોએમ છે એટલે પદ્યના પ્રશ્નોમાં જોશું. ચેપ્ટર નંબર 14 જે છે કહ ઇદમ દુષ્કરમ એ નાટ્ય છે, તેના ક્વેશ્ચન આન્સર છે એ નાટ્ય વિભાગમાં આવશે. આગળ ચેપ્ટર નંબર 15 જય પરાજયો વા. અર્જુન કૃત ભૂલોકમ આગચ્છત. अर्जुन स्वर्गतः भूलोकम् आगच्छत्. अर्जुनः कम् आरुह्य सरोवरम् अगच्छत्. अर्जुनः अश्वम् आरुह्य सरोवरम् अगच्छत्. अपरिचितं जनम् अर्जुनः किं पृष्टवान्? अपरिचितं जनम् अर्जुनः पृष्टवान् को भवान्? कस्मात् तव ईदृशी अवस्था जाता? अपरिचित जनः कः आसीत्? अपरिचित जनः अस्य देशस्य एकः सैनिकः आसीत्. कीदृशा जनः किम् अनुभवयन्तः आसन्? सद्यः विरमिते विश्वयुद्धे
लब्धविजया जनाः विजयोत्सवम् अनुभावयन्तः आसन्। कीदृशः जनः अर्जुनस्य समीपम् आगतवान्? स्वर्णयुवकः कायेन वृद्धः इव भग्नदन्तः धवलकेश सदण्डः एकः जनः अर्जुनस्य समीपम् आगतवान्। भटस्य भार्या केन दिवं गता? भटस्य भार्या विषमयस्य वायोः प्रभावेन निरुद्धश्वासा दिवं गता। महाभूताः कदा शुद्धाः आसन्? पुरातनीये काले महाभारते युद्धे बहूनां जनानां संहारः सञ्जातः। तेन परिवारेषु आपदानां परम्परा अपि प्रवर्तिता, परन्तु तदा महाभूताः शुद्धाः आसन्। विजयोत्सवे संलग्नः अर्जुनः कश्चित् कालम् अनन्तरं किम् अनुभूतवान्? विजयोत्सवे संलग्नः अर्जुनः कश्चित् काल अनन्तरं तृषाम् अनुभूतवान्। लब्धविजयान् जनान् दृष्ट्वा अर्जुनः किं स्मरति? लब्धविजयान् जनान् दृष्ट्वा अर्जुनः पुरातनं महाभारतविजयं तदानीन्तनान् प्राप्तविजयान् जनान् च स्मरति। વચ્ચે પ્રશ્ન 11 અને 12 છે એ આગળના ચેપ્ટરના છે એટલે આપણે જોતા નથી. अपरिचित जनः स्वरेण कीदृशः आसीत्? क्वेश्चन 13 આપણે જોઈ રહ્યા છીએ. अपरिचित जनः स्वरेण कीदृशः आसीत्? अपरिचित जनः स्वरेण युवकः आसीत्. मूढः जनः कीदृशः भवति? मूढः जनः परप्रत्ययेन बुद्धिं भवति. सर्ववस्तुजातं केन प्रदूषितं विषमयं च सज्जातम्. शस्त्र अस्त्र निर्गतेः प्रदूषितेः सर्ववस्तुजातं प्रदूषितं विषमयं च सज्जातम्. 16મું પદ્ય છે. આગળ આપણે જોઈએ 17મો પાઠ. ચેપ્ટર 17 स्वाभाविकं सादृश्यम्. अर्चिः
कस्य विकारः वर्तते। अर्चिः ज्योतिषः विकारः वर्तते। आकारेण कश्चित् कृशः जनः केन सह न तिष्ठति। आकारेण कश्चित् कृशः जनः कृशेन सह न तिष्ठति। केषु पदार्थेषु स्वाभाविकस्य सादृश्य नियमः दृश्यते। अचेतनेषु पदार्थेषु स्वाभाविकस्य सादृश्यस्य नियमः दृश्यते। प्रत्येकः सुवर्णखण्डः कीदृशः भवति। प्रत्येकः सुवर्णखण्डः परस्परम् आकारेण प्रकारेण च भिन्नः भिन्नः भवति। भिन्नेषु पदार्थेषु अपि कश्चित् एकं स्वाभाविकम् आन्तर्यम् अपि भवति। अस्य सिद्धान्तस्य उपदेशः आचार्येण पतञ्जलिना कस्मिन् कृतः। भिन्नेषु पदार्थेषु अपि कश्चित् एकं स्वाभाविकम् आन्तर्यम् अपि भवति। अस्य सिद्धान्तस्य उपदेशः आचार्येण पतञ्जलिना स्वकीये व्याकरण महाभाष्ये कृतः। स्वाभाविकस्य आन्तर्यस्य प्रतीतः पदार्थेषु कदा भवति। यदा पदार्थाः क्रियायां प्रयुक्ताः भवन्ति तदा ते पदार्थेषु स्वाभाविकस्य आन्तर्यस्य प्रतीतिः भवति। स्वाभाविकी सादृश्ये केषां पशूनां प्रवृत्तिः भवन्ति। स्वाभाविकी सादृश्ये गवादीनां पशूनाम् अपि प्रवृत्तिः भवन्ति। के निकटासनाः भवन्ति। सामाजिके व्यवहारे भोजनार्थ निमन्त्रिताः जनाः आकारातः प्रकारातश्च भिन्नाः भिन्नाः भवन्ति। किन्तु यद् तेषां भोजनविधौ प्रवृत्तिः भवति तदा ते स्वकीयम् आन्तरिकं समानत्वं पश्यन्तः परस्परं निकटासना भवन्ति।
गोष्ठेषु गावः केन सह शेरते? गावः सायंकाले गोष्ठेषु समागत्य स्ववत्सेन सह शेरते। परस्परं भिन्नेषु पदार्थेषु कीदृशम् आन्तर्यं भवति? परस्परं भिन्नेषु पदार्थेषु किञ्चित् एकं स्वाभाविक आन्तर्यं भवति। लोष्टः कस्य विकारः भवति? लोष्टः पृथिव्याः विकारः भवति इति कृत्वा सादृश्यत्वात् पृथ्वीम् एव आगच्छति। અહીંયા ક્રૂ છે પણ હકીકતમાં એ પૃથ્વીમ શબ્દ છે. આપણે ગદ્યના પ્રશ્નો છે એ ચેપ્ટર વાઇઝ જોઈ લીધા. આજે હવે આપણે આગળ બોર્ડની પરીક્ષામાં જે પૂછાયેલા પ્રશ્નો છે માર્ચમાં અને જુલાઈમાં, માર્ચમાં જે મેઇન એક્ઝામ આવે છે ને જુલાઈમાં રિપીટરની આવે છે, તો એ એક્ઝામમાં પૂછાયેલા જો ક્વેશ્ચન છે એ પણ આપણે જોઈએ. માર્ચ 2015 ભોજ્યાદીનાं પદાर्थानां વર્ણनं કૃત્વા કન્યા કિં કૃતવતી? भोज्यादीनां पदार्थानां वर्णनं कृत्वा कन्या अतिथेः भोजनरुचिम् अवर्धयत्. प्रवाहरूपे परिवारे किं वहति? प्रवाहरूपे परिवारे स्नेहरूपं जलं वहति. धर्मक्रोधयोः एकत्र वृत्तिः कीदृशी? धर्मक्रोधयोः एकत्र वृत्तिः पयः पावकयोरिव निसर्ग विरोधिनी अस्ति. कः विगत दृष्टिः जातः? अपरिचितस्य जनस्य पुत्र विगत दृष्टिः जातः. साक्षीभूतेन मनुष्येण सदैव किमर्थं प्रयत्नः कर्तव्यः? साक्षीभूते मनुष्येण सदैव बोधप्राप्तये प्रयत्नः कर्तव्यः. किं सम्प्राप्य वित्तदासः प्रसन्नः सज्जातः? अपत्यरूपेण भूतनानि ત્યાં નૂતનાની આવશે. अपत्यरूपेण नूतनानि पात्राणि सम्प्राप्य वित्तदासः प्रसन्नः सज्जातः. भोजेन विरचितं व्याकरणं केन नाम्ना प्रसिद्धम् अस्ति? भोजेन विरचितं व्याकरणं सरस्वती कंठाभरण नामना
प्रसिद्धम् अस्ति। धीवराणां वचनं कीदृशम् आसीत्? धीवराणां वचनं वज्रतुल्यं तीक्ष्णम् आसीत्। देशान् भ्रमन् शक्तिकुमारः कुत्र समागतः? देशान् भ्रमन् शक्तिकुमारः कावेरीतीरपत्नेन समागतः। क्रोधान्धस्य किम् अन्धकारी भवति? क्रोधान्धस्य विद्या अन्धकारी भवति। सरोवरस्य जलं कीदृशम् आसीत्? सरोवरस्य जलं सगरम् आसीत्। कः मत्स्यः धीवरेः व्यापादितः? यत् भविष्यन्नाम मत्स्य धीवरेः व्यापादितः। श्रेष्ठीपुत्रस्य नाम किम् आसीत्? श्रेष्ठीपुत्रस्य नाम शक्तिकुमार आसीत्। हेमचन्द्राचार्य रचितस्य अलङ्कारशास्त्रस्य ग्रन्थस्य नाम किम् अस्ति? हेमचन्द्राचार्येण रचितस्य अलङ्कारशास्त्रस्य ग्रन्थस्य नाम काव्यानुशासनम् अस्ति। कोपकलुषिता मतिः किं न विमृशति? कोपकलुषिता मतिः कार्यम् अकार्यं वा न विमृशति। कूटनाथः किमर्थं पात्राणि अयाचत? कूटनाथः अतिथिभूतानां कुटुम्बीजनानां भोजन आदि कार्यक्रमाय पात्राणि अयाचत। अर्जुनः कस्य समीपं गच्छति? अर्जुनः जयघोषकारकस्य जनसमूहस्य समीपं गच्छति। अपरेद्युः धीवरेः जलाशये किं क्षिप्तम्? अपरेद्युः धीवरेः जलाशये जालं क्षिप्तम्। जो અહીંયા ઉપર જુલાઈ 2017 લખ્યું ને નીચે માર્ચ 19, મતલબ કે પ્રશ્ન છે 2 વાર બંને વર્ષમાં આવી ગયો. જ્યાં જ્યાં ડબલ લખ્યું હોય 2 વર્ષ તો એ
આટલામાં વારંવાર પૂછાયેલો પ્રશ્ન છે એમ સમજવાનો. ઘટોત્કચઃ કસ્ય વચનાत् દૂતઃ ભવતિ? ઘટોત્કચઃ જનાર્દનસ્ય વચનાत् દૂતઃ ભવતિ. निर्जीवानां पात्राणां किं संभवति? निर्जीवानां पात्राणां मरणं न संभवति. कुत्र सुप्तान् भ्रातॄन् निशाचराः न दहन्ति? जतुगृहे सुप्तान् भ्रातॄन् निशाचराः न दहन्ति. कन्या तण्डुलकणान् केन प्रक्षालितवती? कन्या तण्डुलान् जलेन प्रक्षालितवती. वित्तदासः धनिकः अपि क्रीदुषः आसीत्. वित्तदासः धनिकः अपि लुब्धः आसीत्. मुनिवेशस्य का अनुचिता? मुनिवेशस्य हार्यष्टिः इव वृत्तमुक्ता चित्तवृत्ति खलु अनुचिता. सामाजिके व्यवहारे भोजनार्थ निमन्त्रिताः जनाः आकारतः प्रकारातश्च क्रीदुषा भवन्ति. सामाजिके व्यवहारे भोजनार्थ निमन्त्रिताः जनाः आकारतः प्रकारातश्च भिन्नाः भिन्नाः भवन्ति. क्रीदुषः जनः अर्जुनस्य समीपम् आगतवान्. स्वरेण युवकः कायेन वृद्धः इव भग्नदन्तः धवलकेशः सदण्ड एकः जनः अर्जुनस्य समीपम् आगतवान्. क्रीदुषाः जनाः एकस्मिन् स्थाने भ्रमन्ति. व्यसने पतिताः जनाः तरन्तः अपि एकस्मिन् स्थाने परितः भ्रमन्ति. तो आ હતા આપણા ગદ્યના સંસ્કૃત ક્વેશ્ચન આન્સર. તમને આનાથી ખૂબ જ મદદ મળશે સંસ્કૃત ક્વેશ્ચન આન્સર લર્ન કરવા માટે. દરેકે દરેક ક્વેશ્ચન છે એ ફેરબુકમાં આન્સર સાથે લખી રાખજો અને નિયમિત રીતે વાંચતા રહેજો. જેટલું હું કરાવું છું એટલું જો તમે વ્યવસ્થિત ધ્યાન આપી અને એકાગ્ર થઈને કરશો તો પૂરેપૂરા માર્ક્સ છે સંસ્કૃતમાં લાવી શકશો. પણ એ કરવું જરૂરી છે. તો આજે આપણે રાખીએ આટલું. આગળ મળીશું નવા ટૉપિક સાથે. બાય બાય.